त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणं त्रिशाखैर्बिल्वपत्रैश्च अच्छित्रैश्कोमलैः शुभैः तव पूजां करिष्यामि। एकबिल्वं शिवार्पणं सर्वत्रैलोक्यकर्तारं सर्वत्रैलोक्यभावनं सर्वत्रैलोक्यहर्तारम् एकबिल्वं शिवार्पणं। नागाधिराजवलयं नागहारेण भूषितं नागकुण्डलसंयुक्तम् एकबिल्वं शिवार्पणम्। अक्षमालाधरं रुद्रं पार्वतीप्रियवल्लभं चन्द्रशेखरमीशानम् एकबिल्वं शिवार्पणं। त्रिलोचनं दशभुजं दुर्गादेहार्तधारिणं विभूत्यप्यर्चितं देवम् एकबिल्वं शिवार्पणं। त्रिशूलधारिणं देवं नागाभरणसुन्दरं चन्द्रशेखरमीशानम् एकबिल्वं शिवार्पणं। गंगाधरं उमानाथं फणिकुण्डलमण्डितं कालकालं गिरीशं च एकबिल्वं शिवार्पणं। शुद्धस्फटिकसङ्काशं शितिकण्ठं कृपानिधिं सर्वेश्वरं सदा शान्तम् एकबिल्वं शिवार्पणं। सच्चिदानन्दरूपं च परानन्दमयं शिवं वागीश्वरं चिदाकाशम् एकबिल्वं शिवार्पणं। शिपिविष्टं सहस्राक्षं कैलासाचलवासिनं हिरण्यबाहुं सेनान्यम् एकबिल्वं शिवार्पणं। अरुणं वामनं दारं वास्तव्यं शैववास्तवं ज्येष्ठं कनिष्ठं गौरीशम् एकबिल्वं शिवार्पणं। हरिकेशं सनन्दीशं उच्चैर्घोषं सनादनम् अघोररूपकं कुम्भम् एकबिल्वं शिवार्पणं। पूर्वजापरजं याम्यं सूक्ष्मदस्करनायकं नीलकण्ठं जगन्यं च एकबिल्वं शिवार्पणं। सुराश्रयं विषहरं वर्मिणं च वरूधिनं महासेनं महावीरम् एकबिल्वं शिवार्पणं। कुमारं कुशलं कुब्यं वदान्यं च महारथं दौर्यादौर्यं च दैवं च एकबिल्वं शिवार्पणं। दशकर्णं ललाटाक्षं पञ्चवक्त्रं सदाशिवम् अशेषपापसंहारम् एकबिल्वं शिवार्पणं। नीलकण्ठं जगद्वन्द्यं दीननाथं महेश्वरं महापापहरं शम्भुम् एकबिल्वं शिवार्पणं। चूडामणिं कृतविदुं वलयीकृतवासुकिं कैलासनिलयं भीमम् एकबिल्वं शिवार्पणं। कर्पूरकुन्दधवलं नरकार्णवतारकं करुणामृतसिन्धुं च एकबिल्वं शिवार्पणं। महादेवं महात्मानं भुजङ्गाधिपकङ्कणं महापापहरं देवम् एकबिल्वं शिवार्पणं। पूदेशं कण्डपरशुं वामदेवं पिनाकिनं वामे शक्तिधरं श्रेष्ठम् एकबिल्वं शिवार्पणं। फालेक्षणं विरूपाक्षं श्रीकण्ठं भक्तवत्सलं नीललोहितं कट्वाङ्गम् एकबिल्वं शिवार्पणं। कैलासवासिनं भीमं कठोरं त्रिपुरान्तकं वृषाङ्गं वृषभारूढम् एकबिल्वं शिवार्पणं। सामप्रियं सर्वमयं भस्मोद्धूलितविग्रहं मृत्युञ्जयं लोकनाथम् एकबिल्वं शिवार्पणं। दारिद्र्यदुःखहरणं रविचन्द्रानलेक्षणं मृगवाणीं चन्द्रमौळिम् एकबिल्वं शिवार्पणं। सर्वलोकमयाकारं सर्वलोकैकसाक्षिणं
నిర్మలం నిర్గుణాకారం ఏకబిల్వం శివార్పణం సర్వతత్వాత్మకం సాంపం సర్వతత్వవిదూరకం సర్వతత్వస్వరూపం చ ఏకబిల్వం శివార్పణం సర్వలోకగురుం స్థాణుం సర్వలోకవరప్రదం సర్వలోకైకనేత్రం చ ఏకబిల్వం శివార్పణం మన్మదోద్ధరణం శైవం భవం భర్గం పరాత్మకం కమలాప్రియ పూజ్యం చ ఏకబిల్వం శివార్పణం తేజోమయం మహాభీమం ఉమేశం భస్మలేపనం భవరోగ వినాశం చ ఏకబిల్వం శివార్పణం స్వర్గాభవర్గఫలదం రఘునాథవరప్రదం నగరాజసుధాకాంతం ఏకబిల్వం శివార్పణం మంజీరపాదయుగళం శుభలక్షణలక్షితం ఫణిరాజవిరాజం చ ఏకబిల్వం శివార్పణం నిరామయం నిరాధారం నిస్సంగం నిష్ప్రపంచకం తేజోరూపం మహారౌద్రం ఏకబిల్వం శివార్పణం సర్వలోకైకపితరం సర్వలోకైకమాతరం సర్వలోకైకనాథం చ ఏకబిల్వం శివార్పణం చిత్రాంబరం నిరాభాసం వృషభేశ్వరవాహనం నీలగ్రీవం పంచభద్రం ఏకబిల్వం శివార్పణం రత్నకంచుకరత్నేశం రత్నకుండలమండితం నవరత్నకిరీటం చ ఏకబిల్వం శివార్పణం దివ్యరత్నాంగుళీ స్వర్ణ కంఠాభరణభూషితం నానారత్నం మణిమయం ఏకబిల్వం శివార్పణం రత్నాంగుళీయ విలసత్ కరశాఖానఖప్రభం భక్తమానసకేకం చ ఏకబిల్వం శివార్పణం వామాంగభాగ విలసత్ అంబికా వీక్షణ ప్రియం పుండరీకనిపాక్షం చ ఏకబిల్వం శివార్పణం సంపూర్ణ కామదం సౌఖ్యం భక్తేష్ట ఫలకారణం సౌభాగ్యదం హితకరం ఏకబిల్వం శివార్పణం అప్రమేయ గుణాధారం వేదకృత్రూప విగ్రహం ధర్మాధర్మ ప్రవృత్తం చ ఏకబిల్వం శివార్పణం నానాశాస్త్రగుణోపేతం స్ఫురన్మంగళ విగ్రహం విద్యా విభేదరహితం ఏకబిల్వం శివార్పణం గౌరీ విలాస సదనం జీవ జీవ పితామహం కల్పాంత భైరవం శుభ్రం ఏకబిల్వం శివార్పణం సుఖదం సుఖనాశం చ దుఃఖదం దుఃఖనాశనం దుఃఖావదాన భద్రం చ ఏకబిల్వం శివార్పణం సుఖరూపం రూపనాశం సర్వధర్మఫలప్రదం అతీంద్రియం మహామాయం ఏకబిల్వం శివార్పణం సర్వపక్షిమృగాకారం సర్వపక్షిమృగాధిపం సర్వపక్షిమృగాధారం ఏకబిల్వం శివార్పణం జీవాధ్యక్షం జీవవంద్యం జీవజీవనరక్షకం జీవకృజ్జీవహరణం ఏకబిల్వం శివార్పణం విశ్వాత్మానం విశ్వవంద్యం వజ్రాత్మా వజ్రహస్తకం వజ్రేశం వజ్రభూషం చ ఏకబిల్వం శివార్పణం గణాధిపం గణాధ్యక్షం ప్రళయానలనాశకం జితేంద్రియం వీరభద్రం ఏకబిల్వం శివార్పణం త్రయంబకం మృడం శూలం అరిషడ్వర్గనాశకం దిగంబరం క్షోభనాశం ఏకబిల్వం శివార్పణం కుందేందు శంఖధవళం భగనేత్ర పిదుజ్వలం కాలాగ్నిరుద్రం సర్వజ్ఞం ఏకబిల్వం శివార్పణం కంబుగ్రీవం కంపుకంఠం ధైర్యదం ధైర్యవర్తకం చార్దూల శర్మవశనం ఏకబిల్వం శివార్పణం జగదుత్పత్తి హేతుంచ జగత్ప్రళయకారిణం పూర్ణానంద స్వరూపం చ ఏకబిల్వం శివార్పణం స్వర్ణకేశం చ మహత్తేజం
पुण्यश्रवणकीर्तनं ब्रह्माण्डनायकं तारम् एकबिल्वं शिवार्पणं मन्दारमूलनिलयं मन्दारकुसुमप्रियं बृन्दराकप्रियधरम् एकबिल्वं शिवार्पणम् महेन्द्रियं महाबाहुं विश्वासपरिपूरकं सुलभं लभ्यम् एकबिल्वं शिवार्पणम् बीजाधारं बीजरूपं निर्बीजं बीजवृद्धिदं परेशं बीजनाशं च एकबिल्वं शिवार्पणम् युगाकारं युगाधीशं युगकृत् युगनाशकं युगेशं युगनाशं च एकबिल्वं शिवार्पणम् दूर्जडिं पिङ्गळजडं जडामण्डलमण्डितं कर्पूरगौरं गौरीशम् एकबिल्वं शिवार्पणम् सुरावासं जनावासं योगीशं योगपुङ्गवं योगदं योगिनां सिंहम् एकबिल्वं शिवार्पणम् उत्तमानुत्तमं तत्त्वम् अन्धकासुरसूदनं भक्तकल्पद्रुमं सोमम् एकबिल्वं शिवार्पणम् विचित्रमाल्यवसनं दिव्यचन्दनचर्चितं विष्णुब्रह्मादिवन्द्यं च एकबिल्वं शिवार्पणम् कुमारं पितरं देवं सिदसुन्दरकलानिधिं ब्रह्मशत्रुं जगन्मित्रम् एकबिल्वं शिवार्पणम् लावण्यं मधुराकारं करुणारसवारिधिं भ्रुवोर्मध्ये सहस्रार्चिम् एकबिल्वं शिवार्पणम् जडाधरं पावकाक्षं रुक्षेशं भुवननायकं कामदं सर्वदा गम्यम् एकबिल्वं शिवार्पणम् शिवं शान्तं उमानाथं महाध्यानपरायणं ज्ञानप्रदं कृत्तिवासम् एकबिल्वं शिवार्पणम् वासुक्युरगहारं च लोकानुग्रहकारिणं ज्ञानप्रदं कृत्तिवासम् एकबिल्वं शिवार्पणम् शशाङ्कधारिणं भर्गं सर्वलोकैकशङ्करं शुद्धं च शाश्वतं नित्यम् एकबिल्वं शिवार्पणम् चरणागतदीनार्ति परित्राय परायणं गम्भीरं च वषट्कारम् एकबिल्वं शिवार्पणम् भोक्तारं भोजनं भोज्यं जेतारं जितमानसं करणं कारणं जिष्णुम् एकबिल्वं शिवार्पणम् क्षेत्रज्ञं क्षेत्रपालं च परात्यैकप्रयोजनं व्योमकेशं भीमवेशम् एकबिल्वं शिवार्पणम् भवग्नं तत्कुणोपेदं क्षोदिष्टं यमनाशकं हिरण्यगर्भं हेमाङ्गम् एकबिल्वं शिवार्पणम् दक्षं चामुण्डजनकं मोक्षदं मोक्षदायकं हिरण्यदं हिरण्यरूपं च एकबिल्वं शिवार्पणम् महाश्मशाननिलयं प्रच्छन्नस्फटिकप्रभं वेदाश्वं वेदरूपं च एकबिल्वं शिवार्पणम् स्थिरं स्वधर्ममानापं ब्रह्मण्यं च श्रियं विभुं जगन्निवासं प्रथमम् एकबिल्वं शिवार्पणम् रुद्राक्षमालाभरणं रुद्राक्षप्रियवत्सलं रुद्राक्षभक्तसंस्तोमम् एकबिल्वं शिवार्पणम् फणीन्द्रविलसत्कण्ठं भुजङ्गाभरणप्रियं दक्षाध्वरविनाशं च एकबिल्वं शिवार्पणम् नागेन्द्रविलसत्कर्णम् अहीन्द्रवलयावृतं मुनिवन्द्यं मुनिश्रेष्ठम् एकबिल्वं शिवार्पणम् मृगेन्द्रशर्मवसनं मुनीनामेकजीवनं सर्वदेवादिपूज्यं च एकबिल्वं शिवार्पणम् निधनेशं धनाधीशम् अभवृत्तिविनाशनं लिङ्गमूर्तिम् अलिङ्गाख्यम् एकबिल्वं शिवार्पणम् भक्तकल्याणदं व्यस्तं वेद वेदान्त संस्तुतं कल्पकृत् कल्पनाशं च एकबिल्वं शिवार्पणम् घोरपातकतावाग्निं जन्म कर्म विवर्जितं
कपालमालाभरणम् एकबिल्वं शिवार्पणम् मादङ्गसर्मवशनं विराट् रूपविदारकं विष्णुक्रान्तम् अनन्तं च एकबिल्वं शिवार्पणम् यज्ञकर्मफलात्यक्षं यज्ञविघ्नविनाशकं यज्ञेशं यज्ञभोक्तारम् एकबिल्वं शिवार्पणम् कालाधीतं त्रिकालज्ञं दुष्टनिग्रहकारकं योगिमानसपूज्यं च एकबिल्वं शिवार्पणम् महोन्नतं महाकायं महोदरं महाभुजं महावक्त्रं महावृद्धं एकबिल्वं शिवार्पणम् सुनेत्रं सुललाटं च सर्वं भीमपराक्रमं महेश्वरं शिवकरम् एकबिल्वं शिवार्पणम् समस्तजगदाधारं समस्तगुणपारकं सत्यं सत्यगुणोपेदम् एकबिल्वं शिवार्पणम् माघकृष्णचतुर्दश्यां पूजार्थं च जगद्गुरोः दुर्लभं सर्वदेवानाम् एकबिल्वं शिवार्पणम् तत्रापि दुर्लभं मन्ये नभो मासेन्दुवासरे प्रदोषकाले पूजायाम् एकबिल्वं शिवार्पणम् सालग्रामेषु विप्राणां तटाकशतकूपयोः कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् तुलसीबिल्वनिर्गुण्डीं जम्बीरामलकं तथा अघोरपापसंहारम् एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रैश्च पूजयेत् नन्दिकेश्वरम् मुच्यते सर्वपापेभ्यः एकबिल्वं शिवार्पणम् सालङ्कृतं सदामृते कन्याकोटिसहस्रकं साम्राज्य पृथ्वीदानं च एकबिल्वं शिवार्पणम् दशकोटितुरङ्गाणाम् अश्वमेधसहस्रकं सवत्सकोटिधेनूनाम् एकबिल्वं शिवार्पणम् चतुर्वेदसहस्राणि भारतादिपुराणकं साम्राज्य पृथ्वीदानं च एकबिल्वं शिवार्पणम् सर्वरत्नमयं मेरुं काञ्चनं दिव्यवस्त्रकं तुलाभारं शतावर्तम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवदर्शनम् प्रयागमाधवं दृष्ट्वा एकबिल्वं शिवार्पणम् अष्टोत्तरशतश्लोकैः स्तोत्राद्यैः पूजयेत् सथा त्रिसन्ध्यं मोक्षमाप्नोति एकबिल्वं शिवार्पणम् तन्दिकोटिसहस्राणां भूहिरण्यसहस्रकं सर्वक्रतुमयं पुण्यम् एकबिल्वं शिवार्पणम् पुत्रपौत्रादिकं भोगं भुक्त्वा शास्त्रयतेप्सितम् अन्ध्ये च शिवसायुज्यम् एकबिल्वं शिवार्पणम् विप्रकोटिसहस्राणां वित्तदानां च यत्फलं तत्फलं प्राप्नुयात् सत्यम् एकबिल्वं शिवार्पणम् त्वन्नाम कीर्तनं तद्वत् तव पादाम्बुजं भजेत् जीवन्मुक्तो भवेत् नित्यम् एकबिल्वं शिवार्पणम् अनेकदानफलदम् आनन्दसुकृतादिकं तीर्थयात्राखिलं पुण्यम् एकबिल्वं शिवार्पणम् त्वं मां पालय सर्वत्र पदध्यानकृतं तव भवनं शाङ्करं नित्यम् एकबिल्वं शिवार्पणम् अष्टोत्तरशतं बिल्वं योर्चयेत् लिङ्गमस्तके अधर्वोक्तं वधेत्यं सः एकबिल्वं शिवार्पणम् अज्ञानेन कृतं पापं ज्ञानेनाभिविकृञ्चयत् तत्सर्वं नाशमायात् एकबिल्वं शिवार्पणम् अमृतोद्भववृक्षस्य महादेवप्रियस्य च मुच्यन्ते कण्टकादात् कण्डेभ्यो हि मानवाः एकैकबिल्वपत्रेण
कोटियज्ञफलप्रदं भवेत् महादेवस्य पूजार्थम् एकबिल्वं शिवार्पणम् एककाले पठेन्नित्यं सर्वशत्रुनिवारणम् द्विकाले च पठेन्नित्यं मनोरथफलप्रदम् त्रिकाले च पठेन्नित्यम् आयुर्वर्षोधनप्रदम् अचिरात् कार्यसिद्धिं च लभते नात्र संशयः एककाले द्विकालं वा त्रिकालं यः पठेन्नरः लक्ष्मीप्राप्ति शिवावासः शिवेन सह मोदते कोटिजन्म कृतं पापम् अर्चनेन विनश्यति सप्तजन्म कृतं पापं श्रवणेन विनश्यति जन्मांध्र कृतं पापं पठनेन विनश्यति दिवारात्र कृतं पापं दर्शनेन विनश्यति क्षणे क्षणे कृतं पापं स्मरणेन विनश्यति पुस्तकं धारयेत् देही आरोग्यं भयनाशनम्। जय जय शंकर, हर हर शंकर।